नमस्ते प्रिय प्रेक्षकाः। अत्र मेल्पत्तूरु नारायणभट्टवाद्येन विरचितात् श्रीमन्नारायणीयात् हिरण्याक्ष वधं भूदेव्याः मोचनं च इति 13तम दशकात् समुद्धृतः पञ्चमः श्लोकः अहमत्र पठामि। गतोन्मर्ते तस्मिंस्तव खलु गदायां दिदिभुवो गदाघाताद् भूमौ झटिति पतिदायामहः भोः मृदुस्मेरास्यस्त्वं धनुजकुलनिर्मूलनक्षणं महाचक्रं स्मृत्वा करभुवि दधानो रुरुचिषे। अतः श्लोकस्य पदच्छेदः गदोन्मर्दे तस्मिन् तव खलु गदायां दिदिभुवः गदाघातात् भूमौ झटिति पतिदायाम् अहः भोः मृदुस्मेरास्यः त्वं धनुजकुलनिर्मूलनक्षणं महाचक्रं स्मृत्वा करभुवि दधानः रुरुचिषे। अनन्तरं श्लोकस्य अन्वयः तस्मिन् गदोन्मर्दे तव गदायां खलु दिदिभुवः गदाघातात् अहः झटिति भूमौ निपतितायां सत्यां भो त्वं मृदुस्मेरास्यः धनुजकुलनिर्मूलनक्षणं महाचक्रं स्मृत्वा करभुवि दधानः रुरुचिषे। अतःपरं श्लोकस्य आशयश्च तस्मिन् गदायुद्धमध्ये हिरण्याक्षस्य अतिप्रहरेण गदाप्रहारेण भवतः गदा भूमौ पतिते सति समन्दहासयुक्तेन मुखेन सहितः भवान् असुरवंशोन्मूलने सुशक्तं स्वसुदर्शन चक्रं करयोः स्मरणेन आवहन् विरराज। भो भगवन् अहो आश्चर्यम्। धन्यवादः।